पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सप्रसन्नां प्रसादामुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपमिलिरानिन्दुशीतलां अहलासजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याग्रं श्रियं भास्करीं पिङ्गनिलयां नरारोहां यशस्विनीं वसुन्धरां उदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं सैन्यं शुभप्रदां नृपवेश्मनदानन्दां वरलक्ष्मीं वसुप्रदां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायण समाश्रितां दारिद्र्यदंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गा महाकालीं ब्रह्म विष्णु शिवात्मिकां त्रिकालज्ञ